अथ 24 सर्गः। तामाशु वेगेन दुरासदेन त्वभिप्लुताम् शोकमहार्णवेन पश्यंस्तदा बाल्यनुजस्तरस्वी भ्रातुर्वधेन प्रतिमेन तेपे समाश्पपूर्णेन मुखेन पश्यन् क्षणेन निर्विण्णमनामनस्वी जगाम रामस्य शनैः समीपम् भृत्यैर्वृतः सम्परिदूयमानः सतम् समासाद्य गृहीतचापमुदात्तमाशीविषतुल्यबाणम् यशस्विनम् लक्षणलक्षिताङ्गमवस्थितम् राघवमित्युवाच यथा प्रतिज्ञातमिदम् नरेन्द्र कृतम् त्वया दृष्टफलम् च कर्म ममाद्य भोगेषु नरेन्द्रसूनो मनो निवृत्तम् हत जीवितेन अस्याम् महिष्याम् तु भृशम् रुदत्याम् पुरेति विक्रोशति दुःखतप्ते हते नृपे संशयितेऽङ्गदे च न रामराज्ये रमते मनो मे क्रोधादमर्षादति विप्रधर्षात् भ्रातुर्वधो मेऽनुमतः पुरस्तात् हते त्विदानीम् हरियूथपेऽस्मिन् सुतीक्ष्णमिक्ष्वाकुवरप्रतप्स्ये श्रेयोऽद्य मम शैलमुख्ये तस्मिन् निवासश्चिरमृष्यमूके यथा तथा वर्तयतः स्ववृत्त्यानेमम् निहत्य त्रिदिवस्य लाभः नत्वा जिघांसामि चरेति यन्मामयम् महात्मामतिमानुवाच तस्यैव तद्रामवचोऽनुरूपमिदम् वचः कर्म च मेऽनुरूपम् भ्राता कथम् नाम महागुणस्य भ्रातुर्वधम् राम विरोचयेत राज्यस्य दुःखस्य च वीरसारम् विचिन्तयन् कामपुरस्कृतोऽपि वधो हि मे मतो नासीत् स्वमाहात्म्यव्यतिक्रमात् ममासीत् बुद्धिदौरात्म्यात् प्राणहारी व्यतिक्रमः द्रुमशाखावभग्नोऽहम् मुहूर्तम् परिनिष्टनन् सान्त्वयित्वा त्वनेनोक्तो न पुनः कर्तुमर्हसि भ्रातृत्वमार्यभावश्च धर्मश्चानेन रक्षितः मया क्रोधश्च कामश्च कपित्वम् च प्रदर्शितम् अचिन्तनीयम् परिवर्जनीयमनीप्सनीयम् खनवेक्षणीयम् प्राप्तोऽस्मि पाप्मानमिदम् वयस्य भ्रातुर्वधात्वाष्ट्रवधादिवेन्द्रः पाप्मानमिन्द्रस्य महीजलम् च वृक्षाश्च कामम् जगृहस्त्रियश्च को नाम पाप्मानमिमम् सहेत शाखामृगस्य प्रतिपत्तुमिच्छेत् नार्हामि सम्मानमिमम् प्रजानाम् न यौवराज्यम् कुत एव राज्यम् अधर्मयुक्तम् कुलनाशयुक्तमेवम् विधम् राघव कर्म कृत्वा पापस्य कर्तास्मि विगर्हितस्य क्षुद्रस्य लोकापकृतस्य लोके शोको महान् मामभिवर्तते यम् वृष्टेर्यथा निम्नमिवाम्बुवेगः सोदर्यघातापरगात्रवालः सन्तापहस्ताक्षिशिरो विषाणः एनो मयो मामभिहन्ति हस्ती दृप्तो नदीकूलमिव प्रवृद्धः अम्होबतेदम् ब्रवराविषह्यम् निवर्तते मे हृदि साधुवृक्तम् अग्नौ विवर्णम् परितप्यमानम् किट्टम् यथा राघवजातरूपम् महाबलानाम् हरियूथपानामिदम् कुलम् राघवमन्निमित्तम् अस्याङ्गदस्यापि च शोकतापादर्धस्थितप्राणमितीव मन्ये सुतः सुलभ्यः सुजनः सुवश्यः कुतस्तु पुत्रः सदृशोऽङ्गदेन न चापि विद्येत स वीरदेशो यस्मिन् भवेत् सोदरसन्निकर्षः अद्याङ्गदो वीरवरो न जीवेज्जीवेत माता परिपालनार्थम् विना तु पुत्रम् परितापदीना सा नैव जीवेदिति निश्चितम् मे सोऽहम् प्रवेक्ष्याम्यति दीप्तमग्निम् भ्रात्रा च पुत्रेण च सख्यमिच्छन् इमे विचेष्यन्ति हरिप्रवीराः सीताम् निदेशे परिवर्तमानाः कृत्स्नन्तु ते सेत्स्यति कार्यमेतन्मय्यप्यतीते मनुजेन्द्रपुत्रा
कुलस्य हन्तारमजीवनार्हम् रामानुजानीहि कृतागसम् माम् इत्येवमार्तस्य रघुप्रवीरः श्रुत्वा वचो वालिजघन्यजस्य सञ्जातबाष्पः परवीरहन्ता रामो मुहूर्तम् विमना बभूव तस्मिन् क्षणे भीक्ष्णमवेक्षमाणः क्षितिक्षमावान् भुवनस्य गोप्ता रामो रुदन्तीम् व्यसने निमग्नाम् समुत्सुकः सोऽथ ददर्श ताराम् ताम् चारुनेत्राम् कपिसिंहनाथाम् पतिम् समाश्लिष्य तदाशयानाम् उत्थापयामासुरदीनसत्त्वाम् मन्त्रिप्रधानाः कपिराजपत्नीम् सा विस्फुरन्ती परिरभ्यमाणा भर्तुः समीपादपनीयमाना ददर्श रामम् शरचापपाणिम् स्वतेजसा सूर्यमिव ज्वलन्तम् सुसंवृतम् पार्थिवलक्षणैश्च तम् चारुनेत्रम् मृगशावनेत्रा अदृष्टपूर्वम् पुरुषप्रधानमयम् स काकुत्स्थ इति प्रजज्ञे तस्येन्द्रकल्पस्य दुरासदस्य महानुभावस्य समीपमार्या आर्तातितूर्णम् व्यसनम् प्रपन्ना जगामतारा परिविह्वलन्ती तम् सा समासाद्य विशुद्धसत्त्वम् शोकेन सम्भ्रान्त शरीरभावा मनस्विनी वाक्यमुवाच तारा रामम् रणोत्कर्षणलब्धलक्ष्यम् त्वमप्रमेयश्च दुरासदश्च जितेन्द्रियश्चोत्तमधार्मिकश्च अक्षय्यकीर्तिश्च विचक्षणश्च क्षितिक्षमावान् क्षतजोपमाक्षः त्वमात्तबाणासनबाणपाणिर्महाबलः संहननोपपन्नः मनुष्यदेहाभ्युदयम् विहाय दिव्येन देहाभ्युदयेन युक्तः येनैव बाणेन हतः प्रियो मे तेनैव बाणेन हि माम् जहीहि हतागमिष्यामि समीपमस्य न माम् विना वीररमेत वाली स्वर्गेऽपि पद्मामलपत्रनेत्र समेत्य सम्प्रेक्ष्य च मामपश्यन् न ह्येष उच्चावचताम् रचूडा विचित्रवेषाप्सरसो भजिष्यत् स्वर्गेऽपि शोकम् च विवर्णताम् च मया विना प्राप्स्यति वीरवाली रम्येन गेन्द्रस्य तटावकाशे विदेहकन्यारहितो यथा त्वम् वेत्थ तावद्वनिता विहीनः प्राप्नोति दुःखम् पुरुषः कुमारः तत्त्वम् प्रजानम् जहि माम् न वाली दुःखम् ममादर्शनजम् भजेत यच्चापि मन्येत भवान् महात्मा स्त्रीघातदोषस्तु भवेन्न मह्यम् आत्मेयमस्येति हि माम् जहि त्वम् न स्त्रीवधस्यान्मनुजेन्द्रपुत्र शास्त्रप्रयोगाद्विविधाश्च वेदादनन्यरूपाः पुरुषस्य दाराः दारप्रदानाद्धिनदानमन्यत् प्रदृश्यते ज्ञानवताम् हि लोके त्वम् चापि माम् तस्य मम प्रियस्य प्रदास्यसे धर्ममवेक्ष्य वीर अनेन दानेन न लप्स्यसे त्वमधर्मयोगम् मम वीरघातात् आर्तामनाथामपनीयमानामेवम् गताम् नार्हसि मामहन्तुम् अहम् हि मातङ्गविलासगामिना प्लवङ्गमाना वृषभेण धीमता विना वरार्होत्तम हेममालिना चिरम् न शक्ष्यामि नरेन्द्र जीवितुम् इत्येवमुक्तस्तु विभुर्महात्मा ताराम् समाश्वास्य हितम् बभाषे मा वीरभार्ये विमतिम् कुरुष्व लोको हि सर्वो विहितो विधात्रा तम् चैव सर्वम् सुखदुःखयोगम् लोको ब्रवीत्तेन कृतम् विधात्रा त्रयोऽपि लोका विहितम् विधानम् नातिक्रमन्ते वशगाहितस्य प्रीतिम् पराम् प्राप्स्यसि ताम् तथैव पुत्रश्च ते प्राप्स्यति यौवराज्यम् धात्रा विधानम् विहितम् तथैव न शूरपत्न्यः परिदेवयन्ति आश्वासिता तेन महात्मना त्वप्रभावयुक्तेन परम् तपेन सा वीरपत्नी ध्वनता मुखेन सुवेशरूपा विररामतारा
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 24 सर्गः।